डेफिनेशन ऑफ परीक्षा. परितः ईक्षणं परीक्षा. परीक्ष्यते यथा बुद्ध्या स परीक्षा. परीक्ष्यते व्यवस्थाप्यते वस्तुस्वरूपम् अनया इति परीक्षा. उपलब्धिः साधनं ज्ञानं परीक्षा प्रमाणमित्यनथान्तिरं. प्रमाणैर् अर्थ अवधारणं परीक्षा. परीक्षायस्तु खलु प्रयोजनं प्रतिपत्तिज्ञानं. प्रतिपत्तिर्नाम यो विकारो यथा प्रतिपत्तव्यस्तस्य तथा अनुष्ठानज्ञानं. प्रमाणैर् अर्थ अवधारणं परीक्षा. प्रमाण. प्रमाणं नाम प्रमातः असाधारणं कारणं प्रमाणं. प्रमाणस्य सकलपदार्थव्यवस्थापकत्वं. प्रमायाः करणं प्रमाणं. प्रमीयते अनेन इति प्रमाणं. यथार्थानुभवः प्रमा. तत्साधनं च प्रमाणं. सम्यक् ज्ञानं प्रमाणं. अर्थोपलब्धि हेतुः प्रमाणं. प्रमाणैः अर्थपरीक्षणं न्यायः. प्रमातयेनार्थः प्रमीणोति तत् प्रमाणं. प्रमा सत्यज्ञानं तत्साधनं प्रमाणम्. उपलब्धि साधनानि प्रमाणानि. सम्यक् ज्ञानं प्रमाणं. प्रमाकरणं प्रमाणं. प्रमाणपर्याय. उपलब्धिः साधनं ज्ञानं परीक्षा प्रमाणं मिथ्यर्थान्तरं समाख्यातं वचन सामर्थ्यात्. परीक्ष्यते यथा बुद्ध्या स परीक्षा. प्रमा. यथार्थानुभवः प्रमा. यत्र यदस्ति तत्र तस्यानुभवः प्रमा. तद्वति तत्प्रकारको अनुभवो व. यथार्थ. तद्वति तत्प्रकारको अनुभवः यथार्थः. यथा रजतो रजतमिति ज्ञानम्. अयथार्थ. तदभाववति तत्प्रकारको अनुभवः अयथार्थः. यथा शुक्तो रजतमिति ज्ञानम्. यथार्थ. यत्र यः धर्मः विद्यते तत्र सः अस्तीति ज्ञानं यथार्थ अनुभव. अयथार्थ. यत्र यः धर्मः न विद्यते तत्र सः अस्तीति ज्ञानम् अयथार्थ अनुभवः. स्मृति. संस्कारमात्रजन्यं ज्ञानं स्मृतिः. संस्कारजन्यं ज्ञानं स्मृतिः. अनुभूतविषयसम्प्रमोषः स्मृतिः. दृष्टश्रुत अनुभूतानां स्मरणात् स्मृतिरुच्यते. वक्ष्यन्ते कारणान्यष्टौ स्मृतियैरुपजायते. निमित्तरूपग्रहणात् सादृश्यात् सविपर्ययात्. सत्त्वानुबन्ध अभ्यासात् ज्ञानयोगात् पुनः श्रुतात्. अप्रम. अयथार्थ अनुभवः अप्रमा. प्रमेय. यो अर्थं प्रमीयते तत् प्रमेयं. प्रमाणेनाधिगन्तव्यो अर्थः प्रमेयं. प्रमासम्बन्धविषयः प्रमेयः. प्रमाथ. तत्र यस्येप्स जिज्ञास प्रयक्तस्य प्रवृत्तिः स प्रमाथ. अनुभव. संस्कारमात्रजन्यं ज्ञानं स्मृतिः. तद्भिन्नं ज्ञानम् अनुभव. सृष्टौ विद्यमानानां पदार्थानां केचित् ज्ञानम् इन्द्रियै भवति. केचित् ज्ञानम् अनुभावेन भवति. भूतकालिन घटानां ज्ञानं पुस्तकपठनात् अन्यस्मात् पुरुषादि भवति. तत्र भाषा इति साधनं. संशय. एकस्मिन् धर्मणि विरुद्ध नानार्थविमर्शः संशयः. विपर्यय. मिथ्याज्ञानं विपर्यय. तर्क. तर्कन्ते प्रतिपाद्यन्ते इति तर्कः. प्रमाणसंख्या. प्रत्यक्षम् एकं चार्वाकः. कणाद सुगतौ पुनः. अनुमानं च तच्चापि. सांख्याः शब्दं च तेऽपि च. न्यायैकं देशिनोऽप्येवम्. उपमानं च केचन. अर्थापत्य
सहेतानि चत्वार्याहुः प्रभाकरः अभाव षष्ठन्येतानि भट्ट वेदान्ति न स्तदा संभव ऐतिह्य युक्तानि तानि पौराणिकान् जगुः माध्वस्तु प्रत्यक्षशब्दं चेति प्रमाणद्वयं रामानुजीयास्तु प्रत्यक्षानुमानं शब्दं च इति प्रमाणत्रयमिच्छन्ति चेष्टापि प्रमाणान्तरमिति तान्त्रिकः त्रिविधं खलु रोगविशेषविज्ञानं भवति तद्यथा आप्तोपदेशः प्रत्यक्षः अनुमानं च इति तस्याङ्गवरम् आद्यम् आगम प्रत्यक्ष अनुमान उपमानैर्विरुद्धम् उच्यमानम् उपधारय द्विविधम् एव खलु सर्वं सच्च असच्च तस्य चतुर्विधपरीक्षा तद्यथा प्रत्यक्षम् अनुमानम् आप्तोपदेशं युक्तिश्चेति द्विविधपरीक्षा ज्ञानवतां प्रत्यक्षम् अनुमानं च त्रिविध व सहोपदेशेन सिग्निफिकेन्स् एंड इम्पोर्टेन्स् ऑफ प्रमाण महर्षयस्थे ददृशु यथावज्ञानचक्षुषा परीक्षाकारिणो हि कुशला भवन्ति रोगमादौ परीक्षेत ततो अनन्तरम् औषधं ज्ञानपूर्वकं हि कर्मणां समारम्भं प्रशंसन्ति कुशलाः दर्शनस्पर्शनप्रश्नैः परीक्षेत च रोगिणं रोगं निदानप्राग्रूप लक्षणोपशयाप्तिभिः आप्तोपदेशपरीक्षा प्रमाण त्रिविधं खलु रोगविशेषविज्ञानं भवति तद्यथा आप्तोपदेशः प्रत्यक्षम् अनुमानं च इति त्रिविधे तु अस्मिन् ज्ञानं समुदाये पूर्वम् आप्तोपदेशज्ञानं ततः प्रत्यक्षम् अनुमानाभ्यां परीक्षोपपद्यते किं हि अनुपदिष्टं पूर्वं यत् प्रत्यक्षानुमानाभ्यां परीक्ष्यमाणो विद्यात् आप्तोपदेशो नाम आप्तवचनम् आप्ता हि अवितर्क स्मृति विभाग विधो निष्प्रीति उपताप दर्शिनश्च तेषाम् एवं गुणयोगाद् यद्वचनं तत्प्रमाणम् अप्रमाणं पुनर्मत्तो उन्मत्त मूर्ख शक्त दृष्ट अदृष्टवचनम् इति आप्तवाक्यं शब्दः आप्तस्तु यथार्थवक्ता तत्र आप्तोपदेशो नाम आप्तवचनम् आप्तस्तु यथार्थवक्ता आप्तस्तत्त्वार्थवेदिनः यथार्थदर्शी निर्दोषात् तत् आप्त भवति आप्तोपदेश शब्दस्तु द्विविधः परमाप्त ब्रह्मादिप्रणीतः तथा लौकिकाप्त प्रणीतश्च आप्तलक्षण एंड गुण रजस्तमोभ्यां निर्मुक्त तपोज्ञान बलेन येषां त्रिकालम् अमल ज्ञानम् अव्यहत सदा आप्ताः शिष्ट विबुद्धस्थे तेषां वाक्यम् असंशयं सत्यं वक्ष्यन्ति ते कस्मात् असत्यं नीरजस्तमः साक्षात्करणम् अर्थस्य आप्तिः तया प्रवर्तना इति आप्तः शब्दप्रमाण आप्तवाक्यं शब्दः आप्तोपदेशः शब्दः शब्दो नाम वर्णसंहाम्नयः स चतुर्विधः दुष्टार्थश्च अदृष्टार्थश्च सत्यश्च अनृतश्चेति दृष्टार्थ तत्र दृष्टार्थः त्रिभिर्हेतुभिर्दोषः प्रकुप्यन्ति उपक्रमैश्च प्रशाम्यन्ति श्रोत्रादि सद्भावे शब्दादि ग्रहणम् इति अदृष्टार्थः पुनः अस्ति प्रेत्याभावः अस्ति मोक्ष सत्यो नाम यथार्थभूतः सत्यायुर्वेदोपदेशाः सन्ति सिद्ध्युपायः साध्यानां व्याधीनां
सन्त्यारम्भ फलान् इति अनृथ सत्यविपर्ययश्च अनृतः आगमप्रमाण आगमयति बोधयति सूक्ष्मविप्रकृष्ट अर्थान् इति आगमः शब्दवृत्ति और शब्दार्थबोधक वृत्ति अभिधा वृत्ति अभिधीयते यया स अभिधा स मुख्यो अर्थस्तत्र मुख्यो व्यापारो अस्याभिधीयते लक्षणावृत्ति मुख्यार्थबाधे तद्योगे रूढितो अथ प्रयोजनात् अन्यो अर्थो लक्ष्यते यत् स लक्षणारोपितक्रिया शक्य संबंधो ही लक्षण वाक्य स्वरूप और वाक्यार्थ ज्ञान हेतु वाक्यम पद समूह वाक्यार्थ ज्ञान हेतवः आकांक्ष योग्यता सन्निधिश्च वाक्यार्थ ज्ञाने हेतुः आकांक्ष पदस्य पदांतर व्यतिरेक प्रयुक्त अन्वयानानुभावकत्वम् आकांक्ष योग्यता अर्थाभादो योग्यता सन्निधि पदानाम् अविलम्बेनोच्चारणं सन्निधिः शक्तिग्रह हेतु शक्तिग्रहं व्याकरणोपमान कोशार्थवाक्यात् व्यवहारतश्च वाक्यस्य शेषात् विवृतेर्वदन्ति सन्निध्यतः सिद्धपदस्य वृद्धाः अस्मात् पदादयमर्थो बोधव्य इतीश्वर संकेतः शक्तिः इम्पोर्टेन्स् ऑफ आप्तोपदेश त्रिविधेतु अस्मिन् ज्ञानसमुदये पूर्वम् आप्तोपदेशात् ज्ञानं ततः प्रत्यक्षानुमानाभ्यः परीक्षोपपद्यते आप्त तश्चोपदेशेन प्रत्यक्षकरणेन च अनुमानेन च व्याधीन् सम्यग् विद्याद्विचक्षणः रोगमेकैकम् एव प्रकोपणम् एव योनिम् एव उत्थानम् एवम् आत्मानम् एवम् अधिष्ठानमेव वेदनमेव संस्थानम् एव शब्द स्पर्श रूप रस गंधम एवं उपद्रवमेवं वृद्धि स्थान क्षय समन्वितम् एवं उदर्कम् एवं नामनम् एवं योगं विद्यात् तस्मिन्नियं प्रतिकारार्थ प्रवृत्तिरथवा निवृत्तिरिति उपदेशा ज्ञायते।